श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रणं वन्दे रम्यजामातरं मुनिं श्रीमान् वेङ्कटनाथार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः शरणं प्रपद्ये। श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीयोऽध्यायः तत्र 12 श्लोकः। तत्र भाष्यं तस्य अनुवर्तनभागः एवं भगवतः इत्यादि। एवं भगवतः सर्वेश्वरात् आत्मनां परस्परञ्च भेदः पारमार्थिक इति भगवतैवोक्तमिति प्रतीयते। अज्ञानमोहितं प्रति तन्निवृत्तये पारमार्थिकनित्यत्वोपदेश समये अहं त्वम् इमे सर्वे वयम् इति व्यपदेशात् औपाधिक आत्मभेदवादे हि आत्मभेदस्य अतात्विकत्वेन तत्वोपदेशसमये भेदनिर्देशो न संगच्छते। भगवदुक्त आत्मभेदः स्वाभाविक इति श्रुतिरप्याह। नित्यो नित्यानां चेतनश्चेतनानां एको बहूनां यो विदधाति कामान् नित्यानां बहूनां चेतनानां च यः एकः नित्यः चेतनः कामान् विदधाति इत्यर्थः। अज्ञानकृतभेददृष्टिवादे तु परमपुरुषस्य परमार्थभेददृष्टेः निर्विशेषकूटस्थनित्यचैतन्यात्मयाथात्म्य साक्षात्कारात् निवृत्तिरूपा साक्षात्कारात् निवृत्त अज्ञानतत्कार्यतया अज्ञानकृतभेददर्शनं तन्मूल उपदेशादिव्यवहाराश्च न संगच्छन्ते। तत्र न त्वेवाहं जातुनासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् इति भगवान् श्रीकृष्णः उपदिशति। तदपि कदा आत्मोपदेशसमयः। तदानीम् आत्मनां स्वभावं त्वं शृणु इति तम् अर्जुनम् आत्मस्वभावोपदेशसमये आत्मनाम् अयं स्वभावः कः न त्वं न त्वेवाहं जातुनासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयम् अतः परं न भविष्यामः इति न। नाम समेषां सर्वेषाम् आत्मनां स्वभावः नित्यः। सर्वेषाम् आत्मनां यत् अहमपि नित्यः त्वमपि नित्यः एते सर्वेपि नित्याः। सः कथं नित्यः चेत् यथा सः परमात्मा नित्यः तथा इति परमात्मानं नित्यत्वेन रूपेण निगद्य तस्मात् भिन्नः अयं जीवः नित्यः। न केवलम् एकः एषः जीवः नित्यः अपि तु सर्वेपि एते आत्मानः नित्याः।
इति नित्यत्वस्वभाव उपदेशसमये सर्वेषाम् आत्मनां परस्परं भेदं निगदति। अतः आत्मोपदेशसमये एव सर्वेश्वरात् परमपुरुषात् आत्मनां सर्वेषां च परस्परं भेदः निगदितः। स च भेदः अपारमार्थिकः न अपितु पारमार्थिकः। कुतः? परमार्थतत्त्वोपदेशसमये उपदेशात्। नाम सर्वैः अस्माभिः यः अवाप्तव्यः परमपुरुषः परमात्मा तादृश अवाप्त्यात्मक मोक्षात्मक प्राप्त्यात्मक परमपुरुषार्थस्य मोक्षस्य उपदेशसमये एषः उपदिशति। यद् परस्परम् आत्मनां भेदः इत्येव उपदिशति। तदपि साक्षात् भगवानेव उपपादयति। अतः भगवान् उवाच न त्वेवाहं जातु नासम् इत्येव खलु आयाति। भगवतैव आत्मनां भेदस्य परमार्थ उपदेशसमये उपदेशात् आत्मनां परस्परं भेदः तत्त्वम् इति निश्चितं भवति। अभेदः कैश्चिद्भिः उपपाद्यते चेत् स च अभेदः परमार्थरूपः इति तु वक्तुं न शक्यते। तदपि कदा उपदिशति तत्पश्यन्तु। अज्ञानमोहिताय अर्जुनाय उपदिशति। अज्ञानेन मोहितः अयं देहः आत्मा इति देहे एव आत्मप्रतिपत्तिम् अनुसन्धाय देहसम्बन्धे एव बन्धुस्नेहादिना मोहितः अयम् अर्जुनः। तादृशसमये मोहशान्तये मोहनिवृत्तये अज्ञाननिवृत्तये भ्रान्तिनिवृत्तये मोहात् यत् आगतमासीत् देह संबंधिषु एव स्नेहः प्रीतिः देहे एव आत्मत्वबुद्धिः अहम् इति चेत् अयं देहः। अतः देह संबंधिषु मोहः। मोहात् अहं युद्धं न करिष्यामि इत्येवं रूपेण शस्त्रत्यागादिकमपि कृत्वा तूष्णीम् अतिष्ठत्। अतः तदीयमोहशान्तये तस्य मोहः उपशान्तः भवेत्। अतः तन्निवृत्तये पारमार्थिकनित्यत्वोपदेशसमये परमार्थरूपेण चेतनेषु विद्यमानम्
आत्मसु विद्यमानं यत् नित्यत्वं तत्परिचायति। भवानपि नित्यः, अहमपि नित्यः, एतेपि नित्याः। अहमपि भविष्यामि, भवन्तोपि भविष्यन्ति इति पारमार्थिकरूपेणैव आत्मनां नित्यत्वं विद्यमानम् उपदिशति। तदवसरे वदति अहं त्वं एते। चेत् अहं भिन्नः, त्वमपि भिन्नः, एतेपि भिन्नाः, अतः परस्परं भेदः एव तत्त्वम् इति वयं सर्वे इति व्यपदेशात् भगवतैव पारमार्थिकः भेदः एव उक्तः इति ज्ञायते, प्रतीयते। न अयं भेदः उपाध्या आगतः। कोऽयम् उपाधिः? यत् अज्ञानरूप उपाधि। वस्तुतः अहं त्वं एते सर्वेपि एकस्वरूपाः एव, सर्वं ब्रह्मैव। परन्तु प्रपञ्चसम्बन्धात्, देहसम्बन्धात् उपाध्या अयं भेदः आगतः इति औपाधिकभेदवादः अयम् इत्येवं रूपेण चिन्तयामः चेत् वदन्ति औपाधिकभेदवादे हि आत्मभेदस्य अतात्विकत्वात्। औपाधिकभेदवादः इति चेत् आत्मभेदो यो वर्तते सः तत्त्वरूपेण नास्ति। अहमपि ब्रह्मैव, त्वमपि ब्रह्मैव, एतेपि परब्रह्मस्वरूपाः एव, अतः सर्वं खलु इदं ब्रह्म इति भेदस्य, आत्मभेदस्य अतात्विकत्वात् तत्त्वोपदेशसमये भेदनिर्देशः न सङ्गच्छते। यदि भेदनिर्देशः भवेत् तत्त्वोपदेशसमये न भवेत्। हे अर्जुन, विद्यमानं तत्त्वं शृणु, येन तत्त्वश्रवणेन त्वदीयम् अतत्त्वं निर्गच्छति। अतत्त्वनिर्गमने मोहः शान्तो भवति, नाम अज्ञानं निवृत्तं भवति। अतः तन्मोहनिवृत्तये उपदिशति। तदानीम् औपाधिकभेदवादः उच्यते इति तु वक्तुमेव न शक्यते। अतः स्पष्टयन्ति तत्त्वोपदेशसमये भेदनिर्देशो न सङ्गच्छते। अतः भगवदुक्त आत्मभादः, आत्मभेदः यो वर्तते, अहं त्वं एते इत्यादिरूपेण योऽयम् आत्मभेदः भगवता उक्तः वर्तते, सः स्वाभाविकः एव, स्वभावसहजः एव आत्मभेदः। श्रुति तत्र उच्यमानः तत्र प्रमाणं किमिति चेत् श्रुतिरपि तदेव वक्ति। श्रुतिरपि आत्मनां भेदमेव वक्ति। तमेव भेदम् अत्र स्मृतौ श्राव्यते। श्रुतिविरुद्धमिदं वचनं नास्ति, श्रुत्यनुगुणमेव इदं वचनं। श्रुत्यनुगुणम् इदं वचनम् इति चेत् औपाधिकभेदवादः श्रुत्या नोच्यते, अपि तु स्वाभाविकभेदवादः एव उच्यते। कुत्र? नित्यो नित्यानां चेतनानां मध्ये यः नित्यः एकः चेतनः इति वदति। तदानीं चेतनानां मध्ये इति चेत् चेतनेषु बहुत्वम् उक्तं,
एवञ्च चेतनानां मध्येपि परस्परं भेदः वर्तते इति ज्ञायते। तन्मध्ये एकः नित्यः चेतनः इत्येवं रूपेण चेतनानां मध्ये एव एकस्य तस्य चेतनस्य तेभ्यः सर्वेभ्यः अपि पृथग् रूपेण उपदेशात् एतेषां सर्वेषां चेतनानां महाचैतन्येन सह भेदः वर्तते इति ज्ञायते। अतः अयं चेतनः एव महाचेतनः न भवितुमर्हति, अयं जीवः एव परं ब्रह्म न भवितुमर्हति, अयं जीवः आत्मा एव परमात्मा न भवितुमर्हति। अतः परमात्मना सह अभेदः नास्ति, परमात्मना सह भेदः एव अस्ति इति स्पष्टरूपेण ज्ञायते। तद्वाक्यमेव उक्त्वा तस्य व्याख्यानमपि कुर्वन्ति। नित्यानां बहूनां चेतनानां यः नित्यः एकः चेतनः सः किं करोति? कामान् विदधाति। अस्माकं कृते कामान् विदधाति, अस्माकम् इच्छादिकं यद्यद् भवति तत्सर्वमपि परिपूरयति। सः विशेषेण विधानमपि करोति अस्मत्कृते। अतः अयं भेदः अज्ञानकृतभेदः इत्यपि उपपादयितुं न शक्यते। अतः अज्ञानकृतभेददृष्टिवादः यो भवति, अतः तदपि उपपादयति। अज्ञानकृतभेददृष्टिवादे तु भेदः नास्ति, अभेदः एव वर्तते, परन्तु अज्ञानात् एषः स्वां तं भिन्नरूपेण चिन्तयति। वास्तविकम् अभेदं यदा ज्ञायते तदानीं तु भेदः निर्गच्छति। तर्हि अयं भेदः अज्ञानकृतभेदः इत्येवं रूपेण उपपाद्यते चेत् परमपुरुषस्य परमार्थदृष्टेः निर्विशेषकूटस्थनित्यचैतन्य आत्मयाथात्म्यसाक्षात्कार तन्निवृत्त तत्कार्यतया अज्ञानकृतभेददर्शनं तन्मूल उपदेशादिव्यवहाराश्च न संगच्छन्ते। यदि अज्ञानकृतः एव अयं भेदः इत्येवं रूपेण उपदिश्यते तदानीं परमपुरुषस्य यत् परमात्मनः परमार्थदृष्ट्या योऽयम् उपदेशः वर्तते, कः? भगवान् एव स्वयं उवाच इत्येवं रूपेण सः उपदेशं करोति। न त्वेवाहं जातु नासम् इत्यादिना अयम् उपदेशः एव न भवेत्। अयम् उपदेशः भवतीति चेत् भेदवादः यो वर्तते सः अज्ञानकृतभेदवादः सः न भवितुमर्हति। अपि तु ज्ञानकृतः एव भेदवादः परमार्थदृष्ट्या एव उपदिशति। परमार्थदृष्ट्या परमपुरुषः एतस्य अर्जुनस्य अज्ञानमोहितस्य अज्ञाननिवृत्तया उपदिशति। तदानीं क्रियमाणः उपदेशः परमार्थोपदेशः एव भवेत्। तत्तादृशसमये अयम् उपदेशः इत्याकारकः उपदेशव्यवहारः एव न भवेत्। एषः अर्जुनं प्रति रणक्षेत्रे युद्धक्षेत्रे तत्त्वस्य आत्मतत्त्वस्य उपदेशं करोति इति व्यवहारः एव न संगच्छते, परन्तु व्यवहारो अस्ति। अतः अयं भेदः इत्याकारकः अभेदः इत्याकारकः परमार्थरूपेण विद्यमानः न इति तु स्फुटरूपेण ज्ञायते। अतः स्पष्टयति अज्ञानकृतभेददर्शनमपि न सम्भवति, तन्मूलभेद उपदेशोऽपि न भवति।
भेदस्य उपदेशं करोति तर्हि किमर्थः भेददर्शनमेव वर्तते इत्यर्थः। अज्ञानेन एतत् क्रियमाणं भेददर्शनम् इति चेत् तत्त्वोपदेशसमये कथं भवति? तर्हि अज्ञानं तत्त्वं वा? तन्न स्यात्। अतः स्पष्टयति परमार्थदृष्टेः निर्विशेषकूटस्थनित्यचैतन्य आत्मयाथात्म्य साक्षात्कारात् साक्षात्कारात् निवृत्त अज्ञान तत्कार्यतया आत्मयाथात्म्य साक्षात्कारो भवति चेत् अज्ञानमपि अपगच्छति, अज्ञानकृतकार्यमपि अपगच्छति। परमात्मा एवञ्च अहम् आवयोः मध्ये ऐक्यज्ञानमागतं चेत् भेदज्ञानम् अपगच्छति। भेदज्ञानम् अपगतं चेत् भेदकार्यमपि अपगच्छति, नाम प्रपञ्चोऽपि निवृत्तो भवति। यदि प्रपञ्चोऽपि निवृत्तः स्वयमपि नास्ति अहमित्येवं रूपेण, तदानीं भेदेन दृष्ट्वा सः तं दृष्ट्वा अर्जुनं दृष्ट्वा परमात्मा तत्कृते उपदेशं करोति इति कथं सङ्गच्छते? भेददर्शनमपि न स्यात्, भेददर्शन आधारित उपदेशोऽपि न स्यात्, नाम उपदेशोऽपि न सङ्गच्छते। परन्तु दृश्यते उपदेशः। अतः भेदेन दर्शनमेव अस्ति, अभेददर्शनं नास्ति इति ज्ञायते। अतः एतदुपदेशादिकं निखिलमपि अज्ञानेन कृतम्, अज्ञानकार्यात् आगतम् इत्यादिरूपेण उपदेशादि एतत् उपपादनादिकं न भवितुमर्हति इत्यभिप्रायः। तदत्र तात्पर्यचन्द्रिका श्रीमद्वेदान्तदेशिकानाम् अथ इत्यादिना अथ कुमति सौचिक कुमति सौचिक विनिर्मितानां आमूलचूड घटित आमूलचूडम अघटित विघटित जरत कर्पट शकल कंथासगंधानां प्रबंधानां दोषान् स्थालीपुलाकन्यायेन निदर्शयन् प्रथमं शास्त्रोपक्रम विरोधं शास्त्रप्रवृत्त्यनुपपत्तिं च वदति एवमित्यादिना। स्थालीपुलाकन्यायेन दोषान् निदर्शयन् स्थाल्यां तण्डुलं निक्षिप्य पाकः क्रियते। तदानीं प्रत्येकं तण्डुलम् एकैकमपि उपादाय पक्वं भूत्वा इति न पश्यति। एकस्य तण्डुलस्य दर्शनेनापि पक्वम् अपक्वम् इति निर्णयः पक्वापक्वनिर्णयः क्रियते। तद्वत् एतेषाम् अभेदप्रतिपादनार्थम् अभेद एव तत्त्वम् इत्येवं रूपेण प्रतिपादनार्थम् उपवादिताः ग्रन्थाः अनेके। कन्थाशतं ग्रन्थानां कन्थाः नाम
ग्रन्थानां कन्थाः इति चेत् कथं भिन्नभिन्नरूपेण विलिख्य विलिख्य तस्य बन्धनं कृत्वा कृत्वा एवं स्थापितं तादृशानां ग्रन्थानां निचयः एव वर्तते। अतः सम्पूर्णे ग्रन्थकन्थे प्रत्येकः ग्रन्थः उपादाय तत्र सर्वत्रापि पङ्क्ति पङ्क्तिमध्येपि विद्यमानदोषादिकम् आलोकनीयमिति न। तन्मध्ये एकं वा द्वयं वा उपादाय तत्र विद्यमानसारः कः इत्येवं रूपेण परीक्षादिकं क्रियते चेदपि अलं तेनैव एतत् स्फुटरूपेण ज्ञायते। अतः दर्शयति स्थालीपुलाकन्यायेन प्रबन्धानां दोषान् निदर्शयति। कंथा सगंधानां प्रबन्धानां कर्पट शकल कंथा सगंधानां ग्रंथानां एते सर्वेपि ग्रन्थाः अनेके ग्रन्थाः विनिर्मिताः परन्तु कुमत्या विनिर्मिताः। कुत्सितमत्या मूलमेव मतिः कुत्सिता मतिः। कुत्सितमत्या विनिर्मितेषु ग्रन्थेषु कुमतिः एव स्यात्, सुमतिः तु न भवति, यथार्थज्ञानं तु न भवेत्। यतोहि मूलमेव अयथार्थः भ्रमः, भ्रमः मोहः तन्मूलेन विनिर्मितः ग्रन्थः भ्रमप्रमादादिना एव खलु युक्ताः भवेयुः। अतः स्पष्टयति कुमतिसौचिकविनिर्मिता कुबुद्धिसूचनाद्याधारेणैव विनिर्मिताः इति इमे ग्रन्थाः। निर्मितानाम् आमूलचूडमघटित विघटित जरत् कर्पट शकल ग्रन्थासगन्धानाम्। आमूलचूलं ग्रन्थस्य आरम्भात् अन्त्यपर्यन्तम्, आरब्धग्रन्थात् अन्तिमग्रन्थपर्यन्तं सर्वत्रापि अनेके ग्रन्थाः सर्वत्रापि एवमेव। आमूलचूडम् अघटित विघटित जरत्कर्पट शकल सर्वत्रापि केवलम् एतद् ज्ञानादिकम् उपपादनादिकं जीर्णकर्पटशकलवत् भवति। जीर्णकर्पटशकलवत् छिन्न भिन्न कर्पटशकलवत् तत् उपपादनादिकं भवति। कर्पटशकलमिति चेत् छिन्नमपि कर्तुं न शक्यते, भिन्नमपि न कर्तुं शक्यते, तथा विद्यमानवस्तुविशेषः एवं रूपेण विद्यमान उपपादनादिकं तत्र सर्वत्रापि पूर्णरूपेण निरसनमपि कर्तुं न शक्यते। निरसनं विना स्थापयामः किञ्चित् चेत् तदपि कर्तुं न शक्यते। एवं रूपेण विद्यमान कन्थाः नाम ग्रन्थानां बन्धितग्रन्थानां समुदयः कन्थासगन्धानां नाम तैः एव विशिष्टाः। एवं प्रत्येकस्मिन्नपि ग्रन्थे एतादृशकुयुक्त्यादि सन्निहितत्वमेव वर्तते, तद्विना अन्यत् किमपि नास्ति। एवं रूपेण विद्यमानानां एते सर्वेपि एवं रूपेण विद्यमानाः प्रबन्धाः। एतेषां सर्वेषां प्रबन्धानां दोषान्
प्रत्येकम् एकैकमपि ग्रन्थमुपादाय एकैकमपि पत्रमुपादाय एकैकामपि पङ्क्तिमुपादाय वक्तव्यमिति नास्ति। स्थालीपुलाकन्यायेन कुत्रचित् विद्यमानदोषादिकं उपादाय उपपादयामः चेदपि भवितुमर्हति। अतः स्थालीपुलाकन्यायेनैव दोषान् निदर्शयति, दोषान् निर्दिशति। प्रथमम् अत्र आदौ शास्त्र उपक्रमविरोधं शास्त्रप्रवृत्त्यनुपपत्तिं च दर्शयति। आदावेव आरंभे एव उपक्रमे एव विरोधः। शास्त्र उपक्रमे एव विरोधः। किं? शास्त्रे शास्त्र प्रवृत्तिः एव अभेदवादिनां कृते नोपपद्यते। यदि अहमपि त्वमपि एक एव तर्हि अहम् उपदिशामि भवान् शृणोति इति कथं स्यात्? अतः उपदेशमूलेन आगच्छति खलु शास्त्रं। तच्छास्त्रे एव प्रवृत्तिः भवत्कृते नोपपद्यते। ये अभेदः तत्त्वम् इत्येवं रूपेण उपपादयन्ति, पारमार्थिकरूपेण अभेदोपदेशः एव वर्तते इति ये चिन्तयन्ति उपपादयन्ति, तैः शास्त्र अध्ययने एव तैः शास्त्र अध्ययने एव प्रवृत्त्यादिकं न कुर्यात्। कुतः? अभेदात्। अभेदात् सः उपदिशति, अहं शृणोमि इति कथं स्यात्? अतः स्पष्टयति शास्त्र प्रवृत्ति अनुपपत्तिमेव वदति आदौ एवमित्यादिना। एवं भगवतः सर्वेश्वरात् आत्मनां परस्परं च भेदः पारमार्थिकः इति भगवतैव उक्तम्। अतः अभेदवादिभिः शास्त्रप्रवृत्तिः न कार्यः प्रणकार्या। एवं तत्त्वोपदेशप्रवृत्तशास्त्रारम्भोक्तिप्रकरणे एवम् इत्यस्य एवं शास्त्रारम्भप्रकरणे तत्त्वोपदेशसमये भगवतः सर्वेश्वरात् आत्मनां परस्परं च भेदः। भगवतः सर्वेश्वरात् आत्मनां भेदः, आत्मनां च परस्परं भेदः। भगवान् सर्वेश्वरः इति चेत् भगवतः सर्वेश्वरात् इति वदति खलु। कोऽयं भगवान्? भगः अस्मिन् अस्ति इति भगवान्। भगः ऐश्वर्यं। किमैश्वर्यम्? उभयलिङ्गत्वरूपम् ऐश्वर्यं परमपुरुषे वर्तते। किं तत्? हेयप्रत्यनीकत्वं समस्तकल्याणगुणाकरत्वम्। अतः स्पष्टयन्ति भगवतः सर्वेश्वरात् सर्वस्यापि ईशरूपेण वर्तते इति परमैश्वर्ये ईश्वरः अयम्। सर्वेभ्यः एतेभ्यः भिन्नः कथमिति चेत् तत्तादृशस्य ऐश्वर्यस्य एतस्मिन् विद्यमानत्वात्। किमिदम् ऐश्वर्यं? यत् हेय उभयलिङ्गत्वरूपम् ऐश्वर्यं, हेयप्रत्यनीकत्वं समस्तकल्याणगुणाकरत्वम्। अतः उभयलिङ्गात् इत्येवं रूपेण व्याख्यानं कृत्वा दर्शयति। उभयलिङ्गात् सर्वनियन्तुः सर्वेश्वरः, तस्य निरूपणं सर्वनियन्ता। नियन्तुः अहमिति निर्दिष्टात्
अहम् इत्येवं रूपेण श्लोके परमपुरुषेण निर्दिष्टात् इत्यर्थः। यत् पश्यतु यदि यत् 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 ईश्वरात् जीवानां भेदः पारमार्थिको न स्यात् उभयलिंगत्व दुःखे लिंगत्व दुःखित्वादि स्वभाव संकरः स्यात्। ईश्वरात् जीवानां भेदः पारमार्थिकः यदि न स्यात् तदानीं परमपुरुषे उभयलिंगत्वम् एतस्मिन् जीवे दुःखित्वम् एतदुभयमपि एकमेव स्यात् खलु। भेदः यदि नास्ति तर्हि उभयलिंगत्वमपि परमपुरुषे एव वर्तते, दुःखित्वमपि परमपुरुषे वर्तते इत्येवं रूपेण वक्तव्यं भवति। तत्तु वक्तुमेव न शक्यते। यस्मिन् दुःखित्वं तस्मिन् उभयलिंगत्वं न भवति, यस्मिन् उभयलिंगत्वं तस्मिन् तु दुःखित्वं न स्यात्। अतः स्पष्टयति यदि ईश्वरात् जीवानां भेदः पारमार्थिकः इति न स्यात् तदानीं स्वभावसंकरः स्यात्। केषां स्वभावानाम् उभयलिंगित्व दुःखित्वादीनां च साङ्कर्यं स्यात्। नाम एकस्मिन्नेव उभयलिंगत्वम् एकस्मिन्नेव दुःखित्वम्। तेन अङ्गीकुर्वन्ति परन्तु वदन्ति खलु सर्वेश्वरः इत्युक्तं चेत् भगवान् अत्र तं स्वाम् अहम् इत्येवं रूपेण निर्दिश्य यथा अहं तथा भवान् अपि इत्युपदिशति तदानीं त्वा स्वां तस्मात् भिन्नरूपेण निगदति। यदि स्वयं एवञ्च एषः भिन्नः न एक एव तर्हि स्वस्मिन् विद्यमानं सर्वेश्वरत्वं नाम उभयलिंगत्वम् एवञ्च तस्मिन् विद्यमानं जीवे विद्यमानं दुःखित्वम् उभयमपि एकस्मिन्नेव इति खलु भवति। यदि अभेदः पारमार्थिकः तदा अतः अहं त्वम् इत्यादिना निर्दिष्टस्य तस्य अर्थं विशदीकृत्य अहमित्यनेन निर्दिष्टे विद्यमानम् उभयलिंगत्वं त्वमित्येवं रूपेण निर्दिष्ट जीवे विद्यमानं दुःखित्वम् उभयमपि एकस्मिन् इति स्यात्। ययोः समानाधिकरण्यमेव न भवितुमर्हति तयोः एकाधिकरणवृत्तित्वम् अङ्गीकर्तव्यं भवति। नाम यद्वयोः अपि एकत्रैव इति चेत् उभयोः साङ्कर्यं स्यात्। अतः स्वभावसंकरः स्यात्। यदि च आत्मनां मिथो भेदः सत्यो न स्यात् समेषां मध्येपि भेदः नास्ति तर्हि अहमपि भिन्नः न त्वमपि मत्तः भिन्नो न अहं बद्धः त्वं मुक्तः एषः बद्धात् मोक्षस्तरे प्रवर्तमानः एषः अध्येता एषः अनध्येता एषः धनी एषः अधनी ज्ञानं नास्ति अज्ञानी ज्ञानी इत्यादि भेदः अपि न स्यात्। बद्ध मुक्त नित्यादि भेदः अपि न स्यात्। स्पष्टयति। उभय यदि च आत्मनां मिथो भेदः सत्यो न स्यात् तदानीं बद्ध मुक्त भेदः शिष्य आचार्य भेदः शिष्य आचार्यादि
व्यवस्था च न उपपद्यते अनुपपत्तिः अनुपपत्तिः स्यात् इति भावः। अतः एवं परस्परं भेदः मिथो भेदः यद् परस्परं भेदः भगवतैव न तु रथ्या पुरुषकल्पेन केनचित् भगवतैव उक्तं रथे विद्यमानेन केनचित् पुरुषेण नोक्तं रथ्या पुरुषः नास्ति अयं सारथिरूपेण विद्यमानः परमपुरुषः एव कश्चित् सारथिः अपरः जीवः किमपि बद्धः वदति इति तु नास्ति भगवतैव उक्तं न तु रथ्या पुरुषेण यद् पुरुषकल्पेन केनचित् उक्तं यद्वा त्वमेव त्वां वेत्थ योऽसि सोऽसि सो अंगवेद यदि वा न वेद इत्युक्तेन भगवता स्वेनैव स्वस्य स्वशरीरभूतजीवानाञ्च तत्त्वमुक्तमिति प्रतीयते इत्यभिप्रायः। यद्वा भगवतैव उक्तम् इति वदति खलु केन येन भगवता श्रुतौ अयं भेदः वर्तते इत्येवं रूपेण उपदिष्टः तेन भगवता उक्तः। यजुर्वेदे त्वमेव त्वां वेत्थ योऽसि सोऽसि इति वक्ति पाठकभागे वर्तते त्वमेव त्वां वेत्थ योऽसि सोऽसि सो अंगवेद यदि वा न वेद सो अंगवेद यदि वा न वेद किग्गस्विद्वनं स उसवृक्ष आसीत् यतोऽद्या वा पृथ्वी इत्यादि वाक्यं स च ऋग्वेदमन्त्रः। अतः वेदे यजुर्वेदे अपि उपपादनमस्ति ऋग्वेदे अपि उपपादनमस्ति उभयमपि संहितायामेव उपपादनं। तत्र भगवता एव स्वेनैव स्वस्वशरीरभूतजीवानाञ्च भगवता एव उपपादितं स्वस्यापि स्वरूपम् उपपादयति स्वस्य शरीररूपेण विद्यमानः अयं जीवः तस्य स्वभावम् उपपादयति नाम आत्मनां स्वभावं परमात्मनः स्वभावं जीवानाञ्च स्वभावं श्रुतौ यथा उपपादितं तथात्र उपदिशति। श्रुतौ जीवानां परस्परं भेदः उक्तः जीवानां स्वस्य च भेदः उक्तः। अतः यथा तत्र उपपादितः तथात्र उपपादनं करोति। भगवतैव स्वेनैव स्वस्य शरीरभूतजीवानाञ्च तत्त्वं श्रुतौ यथा निगदितं तथात्र उक्तम् इति प्रतीयते। श्रुतिविरुद्धमिदं वचनं नास्ति। श्रुतौ तु अभेदेन उपदिशति स्मृतौ तु अत्र गीतायां भेदेन उपदिशति अतः तयोर्मध्ये भेदोऽस्ति इति वक्तुं न शक्यते। श्रुत्युक्तक्रमेणैव उपदिशति तद्विरुद्धरूपेण तु न। अतः यत्र क्वापि अन्यत्र श्रुतौ अहं ब्रह्मास्मि सर्वं खल्विदं ब्रह्मा इत्यादिषु उपपाद्यते अभेदः इत्येवं रूपेण चिन्त्यते स च अभेदः अपि भेदमूलः एव अभेदः नाम भिन्नयोः आवयोः अपि आत्मत्वेन रूपेण अभेदः वर्तते। यथा भिन्नयोः जीवयोः एव समानज्ञानवत्वेन समानधनादिवत्वेन
समानतादिकम् उच्यते तद्वदेव इदं समानतादिकं कथमपि परमपुरुषेण सह जीवस्य अभेदः समानता भवितुमेव नार्हति। यतोहि सः सर्वज्ञः एषः अज्ञः अथवा अल्पज्ञः। ज्ञानिनाम् अज्ञानिनां च यथा अभेदः भवितुं नार्हति तथा अयम्। अतः स्पष्टयति श्रुतौ यथा अभेदः उपपादितः तद्वदेव अत्र उपदिश्यते, अतः तदेव तत्त्वमत्र प्रतीयते। कथं? तत्रापि श्रुतावपि अज्ञानमोहिताय एव तत्त्वोपदेशः, तथा अत्रापि अज्ञानमोहिताय अर्जुनाय भगवता श्रीकृष्णेन तत्त्वोपदेशः। यदि भेदः उपदिश्यते तदानीं यदि अभेदः तत्त्वमिति स्यात् तदानीम् अयम् उपदेशः इति एव न सङ्गच्छते खलु। अज्ञानमोहिताय अर्जुनाय परमपुरुषः इदम् आत्मनां स्वभावं शृणु इति तत्त्वोपदेशः न भवेत्, न सङ्गच्छेत। मोहनिवृत्तये तत्त्वोपदेशः इत्यपि न भवेत्। उपदेशमेव न कुर्यात् अभेदः चेत् कुतः कः कमुपदिशति? शिष्य एव गुरुः, गुरुरेव शिष्यः। तर्हि शिष्याय गुरुः उपदिशति इति तत्त्वोपदेशसमये न भवेत्। अज्ञानमित्येव नास्ति। तर्हि अज्ञानम् अपसरति इत्यपि न भवति। तस्मिन् अज्ञानं मयि ज्ञानम् इत्यपि न स्यात्। उपदिशति, सः शृणोति, तदीयमोहः उपशान्तो भवति, तदुक्तरीत्या युद्धे प्रवृत्तो भवति, स्वकीय वर्णोचितम् आश्रमोचितं च कर्म कृत्वा मोक्षं च अधितिष्ठति। अतः अयम् उपदेशः भेदोपदेशः एव, अभेदोपदेशः न। अतः तत्त्वोपदेशः इति चेत् भेदोपदेशः एव, अभेदोपदेशः कदापि तत्त्वोपदेशः न भवितुमर्हति इति स्फुटरूपेण ज्ञायते इति तत्रैव दर्शयन्ति। अज्ञानमोहितम् अर्जुनं प्रति तन्निवृत्तये इति खलु अस्ति। न हि स्वयं बम्भ्रम्यमाणस्य आप्तेनापि भ्रान्तिरेवोत्पादनीया इति भावः। स्वयं भ्रान्तः चेत् तत्कृते अपि भ्रान्तिः उत्पादनीया इति कथं स्यात्? स्वयं अभेदेन भ्रान्तः तर्हि तत्कृते अपि अभेदेनैव भ्रान्तिः उपपादनीया इति एषः तस्य उपदेशं कथं कुर्यात्? स्वयं बम्भ्रम्यमाणः भ्रान्त्या अतिशायितभ्रान्त्या विद्यमानः इत्यर्थः। आप्तेनापि भ्रान्तिरेव उत्पादनीया। आप्तः किं करोति? स्वयं भ्रान्तः, तत्कृते उपदेष्टा आगत्य किं करोति? पुनरपि भ्रान्तिमेव उपदिशति इति कुरु इति भवति वा? उपदेशः इत्यादि चेत् बम्भ्रम्यमाणस्य तस्य अतिशायितभ्रान्तेः निवृत्तिं कुर्यात्। तदानीमेव सः उपदेष्टा भवितुमर्हति, मार्गदर्शकः भवितुमर्हति, मित्रं भवितुमर्हति। तदेव सन्मित्रस्य लक्षणमपि।
बुद्धाद्यवतारेण असुरादिभ्यः इव अयमुपदेशः किन्न स्यात् इत्यत्रोक्तं तन्निवृत्तये इति। बुद्ध कल्क्यादि अवतारादिकमपि अस्ति, तत्र तो अज्ञानस्य उपदेशादिकं करोति। असुराणां कृते भगवान् एव आगत्य उपदेशं करोति। आसुराणां कृते अयम् उपदेशः, तद्वत् अयम् उपदेशः इति भवति चेत् इति वयं चिन्तयामः चेत् तदपि न भवितुमर्हति। यतोहि तत्र ग्रन्थपङ्क्तौ तन्निवृत्तये इत्युक्तं पश्यतु। मोहितं प्रति तन्निवृत्तये चेत् मोहनिवृत्तये इति स्यात्। मोहितं प्रति मोहः एव उपदिश्यते चेत् मोहितः अतिशायितरूपेण मोहं प्राप्नोति। भ्रान्ताय भ्रमोपदेशे सः संभ्रम्यमाणः एव भवति। परन्तु अत्र मोहिताय कृष्णाय मोहिताय अर्जुनाय मोहशान्तये तन्निवृत्तये उपदेशः। अतः बुद्धाद्यवतारवत् उपदेशः अथवा असुराणां कृते सः मोहिनीरूपं धृत्वा मोहितरूपदर्शनेन कामादिकम् अकरोत् खलु, तदानीमेव खलु सः अमृतं तेभ्यः देवताभ्यः विनियोक्तुं शक्तः अभवत्। तत्तादृश उपदेशः अयं न, अभी तो अयं मोहशान्त्यर्थं क्रियमाणः मित्राय उपदेशः, भक्ताय उपदेशः, शरणागताय उपदेशः, आस्तिकाय उपदेशः। आसुरास्तु ये भवन्ति ते नास्तिकाः भवन्ति। अतः आस्तिकाय अर्जुनाय मोहशान्तये क्रियमाणः उपदेशः। अतः तन्निवृत्तये इत्येवं रूपेण तत्र पङ्क्त्यादिकं वर्तते। मोहनिवृत्त्यर्था गीतोपनिषत् इति भवद्भिरपि स्वीकृत्य व्याख्यानानि च कृतमिति भावः। व्याख्यानं टिप्पणी इत्यादिकमपि कृतं भवद्भिरपि मोहनिवृत्तये एव क्रियमाणं भवति। तर्हि मोहोपदेशः इति कथं स्यात्? अभेदोपदेशः चेत् मोहोपदेशः एव स्यात्। अतः गीतायां शास्त्रे एव अध्यात्मशास्त्रे एव क्रियमाणः उपदेशः अभेदोपदेशः न अपि तु भेदोपदेशः एव। मोहोपदेशः न अपि तु मोहनिवृत्त्युपदेशः एव। सः पूर्वमेव मोहितः, तन्निवृत्तिः क्रियते, तदानीं पुनरपि मोहः एव कार्यते इति चेत् कथं भवेत्? मोहनिवृत्त्यर्था गीतोपनिषदि भवद्भिरपि स्वीकृत्य व्याख्यानानि च कृतम्। अतः तन्निवृत्तये देहभेदाभिप्रायेण बहुवचनं नात्मभेदाभिप्रायेण इति शङ्करोक्तं दूषयति पारमार्थिकेति। अयं भेदः अपारमार्थिकः, परमार्थरूपेण तु अभेदः एव वर्तते। नित्यानां चेतनानाम् इति बहुवचनमस्ति खलु, बहूनां चेतनानाम् इति।
तत् देहभेदाभिप्रायेण कृतः प्रयोगः नित्यानां चेतनानामिति। देहे भेदो अस्ति खलु, अहं त्वम् इत्यादिरूपेण, तदभिप्रायेण कृतः अयं प्रयोगः इति वक्तुं न शक्यते। कुतः इति चेत् देहभेदाभिप्रायेण उपदेशः एतत् सन्दर्भे न भवति, पारमार्थिकसन्दर्भः अयं। देहभेदः तु अपारमार्थिकसन्दर्भः। अतः स्पष्टयति नात्मभेदाभिप्रायेण इति शङ्करेण उक्तं दूषयति पारमार्थिकेति। पारमार्थिकनित्यत्वोपदेशसमये अपारमार्थिकभेदोपदेशसमयेन परमार्थरूपेण एतेषु विद्यमान नित्यत्वस्य उपदेशः क्रियते। केषु? आत्मसु। परमात्मनि यथा नित्यत्वं तथा जीवात्मसु अपि सर्वत्रापि सर्वेष्वपि नित्यत्वम्। अतएव अहं यथा पूर्वम् अभवं तथैव भवन्तः अपि आसन्। अहं यथा अग्रे भविष्यामि तथा भवन्तोऽपि भविष्यन्ति इति सर्वत्रापि बहुवचनप्रयोगपुरस्सरम् उपपादनं करोति। अपारमार्थिकरूपेणैव देहे विद्यमानभेदाभिप्रायेण उपदेशः अयम् इति तु न भवति। तर्हि तत्त्वोपदेशः न स्यात्। अर्जुने समुत्पन्नमोहशान्त्यर्थम् उपदिश्यमान उपदेशः इति न स्यात्। तदर्थमुपदिश्यते उपदिश्यते अयमध्यात्मोपदेशः। अतः इदानीम् एतत् न भवितुमर्हति इत्यभिप्रायः। देहभेदाभिप्रायेण बहुवचनं नात्मभेदाभिप्रायेण इति शङ्करोक्तं दूषयति पारमार्थिकेति। पारमार्थिकनित्यत्वोपदेशसमये न हि असौ न त्वेवाहम् इत्यादि ग्रन्थः भ्रान्तिनिवृत्त्यर्थोपाठः मन्त्रपाठः येन भेदनिर्देशस्य अन्यपरतां मन्येमहि, किन्तु असौ तत्त्वोपदेशरूपः इति भावः। न त्वेवाहम् इत्यादि ग्रन्थः भ्रान्तिनिवृत्त्यर्थं क्रियमाणः मन्त्रपाठः भेदनिर्देशस्य अन्यपरतां मन्येमहि। भेदनिर्देशः देहात्माभिप्रायेण उक्तः, देहाभिप्रायेण उक्तः इति कथं वक्तुं शक्यते? कुतोहि यतोहि तत्त्वोपदेशसमये भवति। असौ तत्त्वोपदेशरूपः नाम पारमार्थिकः। परमार्थस्य तत्त्वस्य विद्यमानस्य उपदेशसमये एवं रूपेण उपदिशति चेत् देहभेदाभिप्रायेण नित्यानां बहूनामिति बहुवचनप्रयोगः इति कथं भवति इति शङ्करेण यत् उपपादितं तदेव न सङ्गच्छते खलु इति भावः। अहम् इति प्रत्यक्त्वेन त्वमिति स्वाभिमुखचेतनान्तरत्वेन इमे इति पराङ्मुख अनेकचेतनत्वेन अहम् इति प्रत्यक्चेतनं परमपुरुषः यद् त्वमिति एतस्य पराक् विद्यमानानां चेतनानां केवलम् एतेषां चेतनानाम् इत्येव न,
ये परम इदानीम् अत्र न सन्ति अन्ये सर्वेपि चेतनाः पूर्वमागताः इदानीं विद्यमानाः अग्रेपि एवं भविष्यन्ति नाम शरीरसम्बन्धादिकं प्राप्य भविष्यन्ति तेषां सर्वेषामेव चेतनानां नित्यत्वम् उपपादयति इति भेदः चेतनानां मध्ये विद्यमानः पारमार्थिकरूपेणैव उपदिशति अपरमार्थरूपेण अयं भेदः इति तु न स्यात् यतोहि तत्त्वोपदेशः परमार्थतत्त्वोपदेशः एव अयं समयः तत्त्वोपदेशार्थमेव विद्यमानः अयं समयः येन भेद किन्तु असौ तत्त्वोपदेशरूपः इति भावः अहम् इति प्रत्यक्त्वेन त्वमिति स्व अभिमुखचेतनः त्वम् इति सः चेतनान्तरं स्वस्मात् भिन्नः तदानीमेव खलु त्वमिति भवति एवं एते चेतनाः इति एतान् अन्यानपि कान् स्वगोष्ठ्यां स्वपक्षे विद्यमानान् तद्गोष्ठ्यां परपक्षे विद्यमानानपि अष्टादश अक्षौहिणी सैन्यगतानां सर्वेषां चेतनानामेव उपवादं करोति भेदम् केवलम् एतेषामेव इति न भूतभविष्यतामपि इत्यर्थः स्वपराङ्मुखानां सर्वेषामपि अनेकचेतनत्वेन सर्वे इति एकोपाधिसङ्गृहीत अनेकव्यक्तित्वेन सर्वे सर्वशब्देन ग्रहणं सर्वेषां ग्रहणं करोतु सर्वेषां ग्रहणं कृत्वा एकव्यक्तित्वेन रूपेण उपपाद्य सर्वे एते इत्यर्थः एते सर्वे एवञ्च अहम् इति मिलित्वा वयम् एते सर्वे अहं मिलित्वा वदामि चेत् वयम् इत्येवं रूपेण भवति एते इत्यनेनापि सर्वे इत्यनेनापि एकः सङ्ग्रहः कृतः स्वामपि तस्मिन् सङ्कलय्य सर्वे वयम् इत्येवं रूपेण उपपादनं करोति वयमिति स्वेन स्वेन सह आत्मतया एकवर्गीकृत अनन्तव्यक्तित्वेन वयम् एकवर्गरूपेण स्वीकृतः परन्तु अनन्तव्यक्तयः वयं सर्वे अनेकव्यक्तित्वेन इति भावः इति व्यपदेशात् इति न ह्यत्र नाहमिति किञ्चिदस्ति न च त्वमिति नाप्ययः नाप्यन्ये इति प्रत्यादेशः कृतः इति भावः इति विशेषेण उपदेशात् व्यपदेशात् अत्र अहं नास्मि त्वं नास्ति नासि एतेपि न सन्ति इति सर्वेषां भेदनिरासः न कृतः अहं नासम् इति न अहमासम् त्वं नासीदिति न अपि तु आसीत् एते नासन् इत्यपि न अपि तु आसन् भविष्यति अपि सर्वे वयं भविष्यामः सर्वे वयं चेत् अहं त्वम् एते सर्वेपि त्वं नास्ति अहं नास्मि एते न सन्ति एते न भविष्यन्ति इति सर्वेषां निषेधः न कृतः निषेधमुखेन अस्तित्वोपदेशः कृतः न इति न इति द्वितीयनिषेधः प्रथमस्य प्रतियोगिं वदति प्रथमनिषेधस्य प्रतियोगिं वदति नाम अस्तित्वं वदति घटाभावः इति चेत् घटस्य निषेधः घटाभावाभावः इति चेत्
घटाभावस्य निषेधः नाम घटस्य सत्त्वम्। अहं नासमिति न इति चेत् मम अभावः आसीदिति न, मम अभावाभावः आसीत्, मम सत्त्वम् आसीत् इत्यर्थः। एवं द्वितीयाभावेन प्रथमाभावप्रतियोगिरूपेण सर्वस्यापि सत्त्वमेव सः उपदिशति। सर्वस्य इत्येवं रूपेण एकगणेन सर्वमिति उपादाय कम् अहं त्वं एते इति सर्वमपि एकगणेन उपादाय तस्य उपपादनं करोति। किम् उपादनं करोति? नित्यत्वोपपादनं करोति। एकगणेन उपपादनवेलायां भेदरूपेणैव सर्वेषां ग्रहणं कृतम्, अभेदरूपेण तु न। अतः पारमार्थिकतत्त्वोपदेशसमये भेदस्य निर्देशात् श्रुत्युक्तक्रमेण भेद एव परमार्थः। भेदः अपरमार्थः इति वक्तुं न शक्यते। कुतः? पारमार्थिकतत्त्वोपदेशसमये भेदस्य व्यपदेशः विशेषेण उपदेशादित्यर्थः। अतः अत्र न अहं न त्वं नाप्यन्ये इति प्रत्यादेशः न कृतः। न हि अत्र प्रत्यादेशः कृतः इति भावः। भास्करमते भेदस्य सत्योपाधिप्रयुक्तत्वात् भेदनिर्देशः उपपद्यते इति शङ्कायां तत्रापि सामान्यतः उक्तं दूषणम् अपरिहार्यमित्याह औपाधिकेति। अभेदः तत्त्वं भेदस्तु औपाधिकः इति भास्करमते उपपाद्यते। अतः औपाधिकभेदवादेति हि वादेहि इत्येवं रूपेण तन्मतमुपादाय अपि उक्तम्। औपाधिकभेदवादेपि आत्मभेदः यो वर्तते उपाधिकृतभेदवादः, उपाधिकृतभेदः तस्यापि अतात्विकत्वेन उपाधिकृतभेदोऽपि तात्विकं नास्ति, नाम पारमार्थिकं नास्ति। पारमार्थिकं तु शुद्धः भेदः एव पारमार्थिकः। उपाधिकृतभेदवादः इत्येवं रूपेण योऽयम् उपदेशः भास्करमते क्रियते तस्य उपाधिप्रयुक्तत्वात् भेदनिर्देशः उपपद्यते इत्येवं रूपेण शङ्का क्रियते चेदपि तामपि शङ्कां निरुध्यते उपपाद्य निरस्य दूषणम् अपरिहार्यम् इति दर्शयति। तत्रापि औपाधिकभेदवादेपि तत्त्वोपदेशसमये भेदनिर्देशः न सङ्गच्छते। उपाधिकृतभेदवादः भवेत् परन्तु उपदेशः अयं तत्त्वोपदेशः। तदानीम् उपाध्या अहं भेदम् उपदिशामि इति कर्तुं न शक्यते। यतोहि यदि तत्त्वम् अभेदः इति स्यात् तदानीं तु उपदेशः एव न भवेत् खलु। मोहशान्तये परमात्मा इति कश्चित् जीवात्मने अर्जुनाय उपदिशति इति कथम् उपदेशः सङ्गच्छेत्? उपदेशः क्रियते, अतः औपाधिकभेदवादेन अयम् उपदेशः इत्यपि वक्तुं न शक्यते। परोपाध्यालीढं विवशमशुभः स्यात्। परः उपाध्या आलीढः इति। औपाधिकभेदवादे हि यतः
औपाधिकभेदवादे आत्मभेदस्य अतात्विकत्वेन तत्त्वोपदेशसमये भेदनिर्देशः न सङ्गच्छते तन्मतेऽपि न सङ्गच्छते कथं भेदः उपाधिकृतः कथमुपाधिकृतः चेत् दृष्टान्तं दर्शयन्ति ते आकाशः एक एव परन्तु घटरूप उपाद्या घटाकाशः मठरूप उपाद्या मठाकाशः कुड्य गृहादि कुड्य उपाध्या गृहाकाशः आलयाकाशः ग्राम उपाध्या ग्रामाकाशः इति भेदो भवत्येव खलु ज्ञानोपाध्या जीवः हाँ एवं रूपेण अत्रापि उपाधिसम्बन्धेनैव भेदः इति तेषाम् उपपादनादिकं यद्वर्तते तदुपादाय अत्र अग्रिमं विवरणं करोति तत् अग्रिमे वर्गे आलोकयामः औपाधिके औपाधिक भेदवादे हि आत्मभेदस्य अतात्विकत्वेन तत्त्वोपदेशसमये भेदनिर्देशो न सङ्गच्छते तत्र हि शब्दः इत्यारभ्य भवेत् तत्र पेन्सिल् मध्ये मार्क् करोतु अग्रिमे वर्गे आलोकयामः।